छिन्नोपि चंदन तरुर नजहाति गंधम वृद्धोपि वारण पतिर नजहाति लीलाम यंत्रार्पितो मधुरताम नजहाति चक्षुः क्षीणोपि नत्यजति शील गुणान् कुलीनः सदा संस्कृत सुगंधि समभिप्सुकाः प्रिय दर्शकाः स्वीकुर्वन्तु सविनयम् अभिवादनमस्य नारायण दत्तस्य अहम् ज्योतिरपि नमस्करोमि सर्वान् नारायण दत्त अपि ज्ञायते कोवा कुलीनः धनीवा गुणीवा ज्योतिः कुलीनत्वं तु सत्यम् उभयथा साध्यम् परं वास्तविकः कुलीनस्त्वसौ एव यस्य प्राशस्त्यं सर्वत्र समम् सत्यम् एतस्मादेव शीलगुणवतां विदुषामेव गीयते सर्वत्र पूजिता स्थितिः विद्वत्त्वं वा नृपत्वं वा नैव तुल्यं कदाचन स्वदेशे पूज्यते राजा विद्वान् सर्वत्र पूज्यते विद्वान् सर्वत्र पूज्यते विद्वान् होना और राजा होना इन दोनों में तुलना करना उचित नहीं। राजा का सम्मान अपने देश में होता है, परंतु विद्वान को सभी जगह सम्मान मिलता है। Being a scholar and a king are never at par. The king gets respect in his own country, while a scholar is respected everywhere. दर्शकाः आधुनिके ही प्रगत तंत्र शास्त्र परे काले पृथिव्यां सर्वे देशाः विशेषेण सन्ति समापन्नाः सामीप्यं वस्तुतः वसुधैव कुटुम्बकम् इत्येषा उक्तिः सार्था प्रतीयते पुनरप्यधुना अस्यैव च वैश्विक कुटुम्बस्य विविध घटकभूतैः देशैः विधीयमानाः बहुविध व्यवहारापि सर्वांगीण वृत्त संसूचने स्वपदम् आदधति इमाश्चैव विश्वव्यापी वार्ताः केन्द्रीकृत्य साररूपेण प्रस्तौति अस्मदीया वार्तावली केन्द्रज प्रभागे लोकसभायां मोदी प्रशासनं विरुध्य विपक्षिभिः प्रस्तुतः अविश्वास प्रस्तावः विफलितः प्रशासन समर्थने 25-300 सदस्यैः विरोधे च 26-100 सदस्यैः मतदानं कृतम् एवं च सदनेन भाजपा सन्नितं राष्ट्रिय लोकतांत्रिक संयुति प्रशासनं प्रति 3 अंकद्वयेन विश्वासः प्रकटितः पश्चिम बंगाले मिदनापुरे एकस्मिन् कृषक सम्मेलने तृणमूल प्रशासनं कट्वालोचयता प्रधानमन्त्रिणा नरेन्द्र मोदिना निगदितं यन् मातुः मृत्तिकायाः मानवतायाश्च गुणगौरवं कुर्वतां यथार्थरूपं प्राकाश्यं गतमस्ति विशिष्टजनवर्गे अनुत्सुके सति पश्चिम बंगाले व्यवहरणम् अशक्यम् प्रधानमन्त्रिणा कतिपयमासेष्वेव तृणमूल शासनपाशात् विमुक्तये लोकाः विश्वासिताः केन्द्र प्रशासनेन इक्षुत्पादक कृषकेभ्यः अन्यदेकम् उपायनं प्रदत्तम् इक्षोः उचित लाभदायि मूल्ये 20 रूप्यकाणां वृद्धिप्रस्तावः मन्त्रिमण्डलेन अनुमतः एवं हि इक्षोः मूल्यं प्रतिक्विण्टलं पादोन 300 रूप्यकमितं भविष्यति अल्पसंख्यक समुदाय कृते छात्रवृत्ति योजनायाः अवधिः 20-2000 वर्षं यावत् समेधितुमपि सम्मतम् विगत कतिपय दिनावधौ देशस्य कतिपय भागेषु जनसम्मर्द द्वारा विधीयमान हत्या प्रकरण सन्दर्भे सर्वोच्च न्यायालयेन अतिरोषः प्रकटितः उक्तं च यत् देशे न कोऽपि जनः विधिनियम व्यवस्थां विच्छेतुं साधिकृतः समाजे विधि व्यवस्था सन्धारणं हि राज्यानां दायित्वम् इति प्रतिपाद्य न्यायालयेन भणितं यद् विषयेऽस्मिन् संसदा विधिः आरचनीयः कांग्रेस नेता पी चिदंबरम तस्य पुत्रः कार्तिश्च सम्मुखीकुरुतः प्रबलतर पाशबन्धम् एयरसेल मैक्सिस प्रकरणे केन्द्रीयान्वीक्षणाभिकरणेन उभावपि अतिरिक्तारोपपत्रे आरोपिणौ विहितौ चिदंबरम वित्तमन्त्रित्वेन पदस्य दुरुपयोगार्थम् आरोपितः रिजर्व बैंकम् अचिरमेव प्रकाशयिष्यति 100 रूप्यकाणां नूतनं मुद्रापत्रम् अस्मिन् मुद्रापत्रे भारतीय रिक्थं नवीनरचनाश्च समाहिताः सुख्यातः साहित्यकारः गीतकारः कविवर्यश्च गोपालदास नीरजः वयसः 93 वर्षे नवदिल्ल्यां पञ्चत्वे निलीनः पद्मभूषण सम्मानितेन गोपालदास नीरजेन हिन्दी चलचित्रेषु सुश्राव्य गीतानि रचितानि वक्त से पिटे पिटे सांस की शराब का
सुमर देख तेरे कारवां गुजर गया गुबार देख तेरे। अमेरिकीय राष्ट्रपतेः डोनाल्ड ट्रम्पस्य, रूस राष्ट्रपतेः व्लादिमीर पुतिनस्य च फिनलैंड राजधान्यां हेलसिंकी नगर्यां प्रथमा शिखर मंत्रणा संवृत्ता। नेतृद्वयेन विविधाः द्विपक्षीय अन्ताराष्ट्रिय विषयाः परिचर्चिताः। विंशति वर्षानन्तरं फ्रांस क्रीडकैः द्वितीयवारं फीफा विश्वचषक फुटबॉल श्रृंखला विजेता। निर्णायक स्पर्धायां फ्रांस वृन्देन क्रोएशिया वृन्दं गोलद्वयं विरुद्ध चतुर्भिः गोलांकैः पराजितम्। दर्शकाः, संस्कृत जगति विगत सप्ताह विशेषेण लक्षणीयः अवर्तत। न किल आषाढस्य प्रथम दिवसे इति प्रथितिं भजमानेन कालिदासस्य संस्मरणेन, अपि तु भारतात् सुदूरं कैनेडा देशस्य वैंकूवर नगरे समायोजितेन 17 विश्व संस्कृत सम्मेलनेन संस्कृतस्य समुन्नता उज्ज्वल पताका इतोपि उत्तङ्गतः उत्तोल्यते देश देशान्तरेषु इति विचिन्त्य नूनं गौरवम् अनुभवामः वयम्। संस्कृताय गौरवास्पदं कीदृगासीत् प्रतित्रिवर्षं समायोज्यमानं विश्वसंस्कृतसम्मेलनं क्रमेस्मिन् इत्येतद् विषयं निरूपयति अस्मदीयो विशिष्टो वार्ताहरः प्रकाशपन्तः। कनाडादेशे वैंकूवर स्थिते सुरम्ये ब्रिटिश कोलंबिया विश्वविद्यालये जुलाई मासे नवमतः त्रयोदश तिथिं यावत् सम्पन्नं 17 विश्व संस्कृत सम्मेलनम् देववाण्याः सौन्दर्यानुरूपमेव निश्शेषा आयोजनस्थली अपि स्वर्गीय प्राकृतिक सौन्दर्य समलंकृतासीत्। उद्घाटन समारोहे मुख्यातिथि पदं विभूषितमासीत् भारतस्य मानव संसाधन विकास मंत्रिणा श्रीमता प्रकाश जावडेकरेण। तेन च समाकारिताः संस्कृतानुरागिणो जनाः संस्कृत माध्यमेन ज्ञान प्रेम्णोः दीप प्रज्वालनाय। Scholars need to pay attention to the ways and means of sustaining, promoting and teaching attractively the very language which has nurtured that knowledge treasure. Unless the language is preserved and popularized as a language by a scholar, unless Sanskrit is used and taught as a vibrant living language by teachers and professors, Sanskrit will be relegated to libraries only. I regularly listen to Doordarshan's Sanskrit Vaartavali, because that is also one program which has popularized Sanskrit and as a spoken language. सम्मेलनेऽस्मिन् देशदेशान्तरेभ्यः 600+ संस्कृतविद्वांसः संस्कृतानुरागिणश्च सहभागिनः अभूवन्। तैश्च संस्कृतोन्नयनविषये संस्कृतप्रचारप्रसारार्थञ्च गहनविचारविमर्शो विहितः। विश्वसंस्कृतसम्मेलने सम्पन्ना शास्त्रचर्चा तथा चैव विविधविषयेषु शोधनिबन्धाः अपि प्रस्तुताः। आंकिकीय प्रविधिः उतवा डिजिटल टेक्नोलॉजी माध्यमेन संस्कृतस्य समृद्धिः किल आसीत् तत्र विशेषः विचारबिन्दुः। सकल विद्वद्भिश्च एतद्विषये स्वीय विचाराः उपस्थापिताः। टेक्स्ट और कोश के संबंध हैं तो आप पढ़ सकते हैं संस्कृत में और क्लिक करके इस शब्द का अर्थ ढूंढ कर सकते हैं। वी हैव अ पैकेज फॉर लर्निंग संस्कृत लैंग्वेज स्किल्स which is the vocabulary and level 1 and panchatantra kathas and starters kit. For grammar we have beautifully designed sandhi and samasa products through games and activities and lot of fun while learning the language. Vishishya sanganakiya sanskrut vibhage asmat samsthanatah cognitive NLP iti vishayam ashritya eye tracking इति यन्त्रम् आश्रित्य यत् परीक्षणम् अस्माभिः कृतं तस्य विषये कश्चन प्रबन्धः प्रस्तुतः आसीत्। सम्मेलनस्थले संस्कृतपुस्तकप्रदर्शिनी अपि आयोजितासीत्। सममेव संस्कृतस्य डिजिटल् टूल्स् इति आङ्किकीयतन्त्रांशाः अपि प्रदर्शिताः। केनडादेशे एतस्मिन् विश्वसंस्कृतसम्मेलनम् अभवत् इति ज्ञात्वा बहु आनन्दः। बहुभ्यः देशेभ्यः जनाः आगतवन्तः, चीनदेशीया, जापानदेशीया, जर्मनदेशतः, सर्वत्र ते संस्कृतं वदन्ति पठन्ति इति ज्ञात्वा बहु सन्तोषः। कनाडादेशे
विश्व संस्कृत सम्मेलने संस्कृतस्य वैश्विकं रूपं दृष्टवान्। सम्मेलनार्थम् आगतैः विविधदेशीय विद्वज्जनैः स्वविचाराः प्रस्तुताः। My name is Peter Pasedach. I'm from Hamburg, Germany. I'm a postdoc, also teaching some Sanskrit, and I've come here to Vancouver to present my paper on the Haravijaya of Ratnakara. I'm working on philosophy and on philosophy in Jainism, and I was also very happy to see philosophy in Mimamsa and yes, in Samkhya and other fields. So that was a great event too, in my sense. Avasaresmin Antarashtriya Sanskrita Adhyayana Samavayasya Adhyakshah Professor Kutumba Shastri Swavicharan Abhivyaktavan. Yathanubhutam maya Bharatat Bharatetara Desebhyopi Aneke Yuva Samskrita Vidvamsaha Bhinna Bhinna Visheshu स्वकीय प्रगल्भ विचारान् प्रस्तुवानाः अस्माभिः उपलक्षिताः। सम्मेलनेस्मिन् कविसमवायोऽपि एकः विशेषेण समायोजितः, तत्र च बहुविधभावरसाप्लाविताः काव्यकृतयः प्रस्तुताः। विमाने वीक्ष श्वेताभ्रं मनो मे मोदते नित्यं पयोदम् पयोदं प्राप्य पार्श्वे खे जनोयं प्रियते गगने शब्दादि शास्त्र विश्रेष्ठं हृदये प्रणमाम्यहम्। कवि समवायेस्मिन् वरिष्ठ कविगणैः सममेव युव कविभिरपि स्वीय कविताभिः संस्कृतानुरागिणः अनुरञ्जिताः। शिष्याश्रद्धालवः सप्त संति अरिष्टस्य मद्गुरोः शिष्या श्रद्धालवः सप्त संति अरिष्टस्य मद्गुरोः आसन्दत्रितयं किञ्च भित्तिकानां चतुष्टयम्। संस्कृत कवि समवायेस्मिन् अन्यतम विशेषता आसीत् उर्दू गजल गीतेः संस्कृतानुवादः। अयं च प्रस्तुतः आसीत् प्रोफेसर अशोक अकलूजकर वर्येण। मैं डर रहा हूं तुम्हारी नशीली आंखों से, न लूट ले ये किसी रोज कुछ पिला के मुझे, भीतोस्मि वामे तवलोचनाभ्याम मध्वा प्रताभ्याम बहुदूरगाभ्याम कदाचित् एदे क्वचन प्रदेशे मा लुण्टतां मां किमपि प्रपाय्य। अस्मिन् हि विश्व संस्कृत सम्मेलने संस्कृतस्य वैश्विक स्वरूपं दृग्गोचरीभूतम्, तत्र च यूरोप चीन मध्य एशिया क्षेत्रस्थैः संस्कृतानुरागिभिः एकमञ्चे समवेतुम् अवसरो लब्धः। मम नाम इमिंगशन, मूलतः चीनदेशजः। इदानीं संस्कृतम् अहम् आक्स्फोर्ड् विश्वविद्यालये पठामि। मम क्षेत्रं व्याकरणम्। नमो नमः, मम नाम राधा ब्लेंडरमैन, एवञ्च इदानीम् अहं USA देशतः आगता बोस्टन् नगरात्, किन्तु मूलतः अहम् उज्बेकिस्तान् देशतः अस्मि। अहं वनेसा, अहं कनाडादेशस्य मोन्ट्रियल् नगरात् 17 विश्वसंस्कृतसम्मेलने भागं स्वीकर्तुम् आगतवती। आगामी विश्व संस्कृत सम्मेलनम् 21-2000 वर्षे ऑस्ट्रेलिया देशे कैनबरा नगरे संपत्स्यते। अस्याः आयोजन समितेः अध्यक्षः आशास्तवान् यत् तत् सम्मेलनमपि संस्कृतस्य महायात्रायै अभिनवायाम रूपं सेत्स्यति। My name is McComas Taylor. I teach Sanskrit at the Australian National University. 21-2000 वर्षे जनवरी मासे 18th विश्व संस्कृत सम्मेलनम् ऑस्ट्रेलिया देशस्य राजधान्यां कैनबरा नगरे भविष्यति। ऐषमः विश्व संस्कृत सम्मेलने सांस्कृतिक कार्यक्रमाणामपि उल्लासः परिलक्षितः। अहमदाबादतः समागतैः संस्कृतोपासकैः नयनाभिरामं गरबा नृत्यं प्रस्तुतम्। अत्र विविध विषयेषु गूढचर्चा, IT विषये, कम्प्यूटेशनल लिंग्विस्टिक्स विषये चर्चा जाता। जगत है सुंदर
विश्वव्यापिनी स्वरूपेस्मिन् इयमस्मदीया संस्कृतगंगा निखिलमपि विश्वं ज्ञानप्रेमपूर्णसंस्कारैः सम्पोषयन्ती निरन्तरं प्रक्रमते. वार्तावल्यै प्रकाशपन्तकृतवृत्तेन सह अहं गवीशद्विवेदी, डीडी न्यूज. संस्कृतेनैव नूनम् अस्मदीया चिरन्तनी संस्कृतिः वैशद्येन प्रकटीक्रियते. संस्कृतेश्चैव अङ्गमेकमस्ति उपासनापराः यात्रोत्सवाः. आषाढमासे प्रवर्तिते सति भारतस्य प्राच्यां प्रतीच्यां च दिशि लोकप्रसिद्धयात्रोत्सवद्वयं विशेषेण भजमानं कीर्त्यास्पदम्. तत्र पूर्वस्यां पुरीनगर्यां भगवतो जगन्नाथस्य वार्षिकी रथयात्रा व्यापकस्तरे लोकेभ्यः श्रद्धास्रोतैव वर्तते. अपरतः प्रतीच्यां च प्रतिष्ठिता भगवतः पाण्डुरङ्गस्य सुख्याता वारी इति नाम्नी पण्डरपुरयात्रा श्रद्धालुचेतांसि सम्मोहयति प्रतिवर्षम्. ओडिशाराज्ये पुरीनगर्यां विश्वविश्रुते परमपावने पुरुषोत्तमक्षेत्रे श्रीमन्दिरे प्रतिवर्षम् आषाढशुक्लपक्षस्य द्वितीयतिथौ श्रीजगन्नाथस्य जगत्प्रसिद्धः नवदिवसव्यापी रथयात्रा महोत्सवः महासमारोहपूर्वकं समनुष्ठीयते. दारुब्रह्मविग्रहरूपेण महाप्रभुः श्रीजगन्नाथः अग्रजेन श्रीबलभद्रेण अनुजया देवी सुभद्रया च साकं सुदर्शनचक्रसमेतं रत्नसिंहासनसमासीनः देशविदेशेभ्यः समवेतैः बृहन्मातृकैः भक्तजनैः समाराध्यते. देशविदेशेभ्यः सर्वेऽपि जनाः आगत्य अत्र एकीभवन्ति, सर्वे एकीभूताः भवन्ति, एकत्वं समत्वमेव अत्र प्रतीकत्वेन स्वीक्रियते. इतिहासकथादिभिः ज्ञायते यत् पुराकाले विष्णुभक्तेन अवन्ती नरपतिना इन्द्रद्युम्नेन दक्षिणमहोदधितटे पुर्यां जगन्नाथमन्दिरं विनिर्मितम्. तस्य धर्मपत्नी आसीत् महाराज्ञी गुण्डिचा. परम्परायां राज्ञी गुण्डिचा श्रीजगन्नाथादीनां मातृश्वसा इति निगद्यते. श्रीबलभद्र सुभद्रा जगन्नाथानां दारुविग्रहाः स्वस्वरथेषु समारूढाः श्रीमन्दिरात् मातृश्वसुः मन्दिरं गच्छन्ति. तत्र नवदिनात्मकनिवासानन्तरम् आषाढशुक्लदशम्याम् एते त्रयोऽपि देवताविग्रहाः श्रीमन्दिरं प्रति निवर्तन्ते. ततोऽग्रिमदिने च देवशयिनी एकादश्यां चतुर्मासावधये योगनिद्राधीनाः भवन्ति. विष्णुरूपो भगवान् जगन्नाथः अग्रजानुजाभ्यां साकं सर्वसाधारणजनानां दर्शननिमित्तं प्रतिवत्सरं स्वयमेव मन्दिरात् बहिरागत्य मुक्तव्योमतले रथारूढो विराजते. अनाथनाथोऽयं जगन्नाथस्वामी नयनपथगामी भवतु मे. प्रतिवर्षम् अस्मिन्नेव कालावधौ अर्थात् आषाढशुक्लपक्षे एकादश्यां तिथौ पण्ढरपुरे महान् जनसागरः न भक्तिसागरः समुदैति. आषाढीवारी इति अस्ति अस्य एकविंशतिदिनात्मकस्य भक्तियात्रोत्सवस्य नाम. स्वीयाराध्यदेवस्य दर्शनपुण्यमधिगन्तुं नियमितरूपेण वारं वारं श्रद्धया सातत्येन च दीर्घकालपर्यन्तं गमनं नाम वारी. न तत्र वरदानापेक्षा न चैव वा भौतिकसुखापेक्षा,
आसेव्यते केवलं भक्तिवासः। आळंदी तीर्थक्षेत्रात संतश्रेष्ठ ज्ञानेश्वरस्य, देहू तीर्थक्षेत्राच्च संत तुकारामस्य पादुका सन्नयनपूर्वकं भक्तवृन्दैः सुदूरं पंढरपुरं यावत् प्रदीर्घ पदयात्रा अनुष्ठीयते। समाजस्य नानावर्गीयाः जनाः वारीयात्रां विदधति। तालं मृदंग वीणावाद्ययुतैः भक्तिगानैः हरिकीर्तनानन्देन नृत्यतां गायतां आबालवृद्धानां समवायैः अश्वक्रीडाभिः रंगावली विलसितेयं वारीयात्रा पंढरपुरं संप्राप्य इंद्रायणी नद्यां सुस्नानपूर्वकं स्वकिल्मिषान् अपनीय परब्रह्मस्वरूपिणः पाण्डुरंगस्य पावनदर्शनपूर्वकं पूर्णताम् उपैति। वारी नाम कायिक वाचिक मानसिक तपसां संघातः। वारी नाम सामाजिक भेदाभेदान् अविगणय्य एकं सत् इति तत्त्वस्य सर्वभूतानुभूतिः। शिवं शान्तमीड्यं वरं लोकपालं परब्रह्मलिंगं भजे पाण्डुरंगं। परब्रह्मलिंगं भजे पाण्डुरंगं। नूनं श्रद्धादरस्नेहादिभावाहेव सिद्ध्यन्ति प्रवर्तकाः अस्मिन् लोके। आम् यथा अस्मदीय दर्शकानां वार्तावली विषयिणी स्नेहभावाभिव्यक्तिरेव प्रवर्तयति अस्मान् नित्यशः नवीनाङ्क विषयसङ्कलनार्थम्। सुहृद् दर्शकाः स्नेहसिक्तभावानां सम्प्रकाशनसन्दर्भे फेसबुक ट्विटर यूट्यूब जीमेल इत्याद्यन्तर्जालीयफलकीयाभिः उत्साहपरामर्शप्रदायिकाभिः भवदीयप्रतिक्रियाभिर्भवामः निश्चयेन आन्दोलिताः वयम्। तत्र च तावत् केरले कोच्चितः सपरिजनं वार्तावली विलोकनपरः एन् रमेशः लिखति यत् प्रस्तोत्रयुग्मेन रोचकतया विधीयमानं पूर्णतः संस्कृतसम्भाषणं वार्तागीतानुवादसंवादसमन्वितं च सर्वं न केवलं शिक्षाप्रदम् अपि तु रोचकमपि भवति। मादृशजनानां कृते तु कार्यक्रमोऽयं संस्कृतशिक्षणाय महान् अवसरदायकः। अस्मदीयः एकः विशिष्टः दर्शकः प्रकाशचन्दकवरमहोदयः प्रशासनपदात् साम्प्रतं निवृत्तः सन् प्रतिसप्ताहं वार्तावलीं दर्शं दर्शं संस्कृतम् अधिगन्तुं सोत्साहं प्रयतते। अत्र भवतां दर्शकानाम् एतत् सर्वं प्रतिक्रियामात्रं पाठं पाठं मोदमानाः वयं। वस्तुतस्तु वार्तावल्याः लोकप्रियतापदं भवद्दर्शकाधीनमेव। प्रियदर्शकाः वार्तावल्याः गीतानुवादस्पर्धा तु सुतरां लोकप्रियताम् आवहति। अपि स्मर्यते वा आस्माकीनं स्पर्धागीतम्? इंसान का इंसान से हो भाईचारा, यही पैगाम हमारा, यही पैगाम हमारा। जगत में हुआ पुराना ऊंच नीच का किस्सा, सबको मिले मेहनत के मुताबिक अपना अपना हिस्सा, सबके लिए सुख का बराबर हो बंटवारा, यही पैगाम हमारा। सुहृद् दर्शकाः अस्य गीतस्य गेयतानुकूलाः मौलिकानुवादाः जुलै मासिकं त्रयोविंशं दिनाङ्कं यावत् अत्र वार्तावल्यै प्रेषणीयाः। निर्णयश्च ततोऽनन्तरं जुलै मासे अष्टाविंशे दिनाङ्के संसूचयिष्यते। दर्शकाः अङ्केऽस्मिन् विश्वसंस्कृतसम्मेलनस्य उल्लेखः पुनः पुनर्विहितोऽस्माभिः। संस्कृतस्य विश्वव्यापित्वमेव प्रमाणयति इङ्ग्लेण्ड् देशीया संस्कृतोपासिका गेब्रियेला बर्नेलः। संस्कृतवाङ्मयं प्रति दत्तमनस्का एषा बहुविधानां संस्कृतस्तोत्राणां गीतानां श्लोकानां च सुमधुरगायनेन रञ्जयति सर्वान्। तदीयामेव संस्कृतगीतिम् एकामत्र प्रस्तुतीकृत्य विरमामो वयम्। गीतमाधुर्येण रसलीनाः भवन्तस्तावत् भवन्तु प्रमोदमापन्नाः। नमो नमः। श्रुतिसूक्तरुचिरमाला शतशास्त्रसूत्रमूला ऋषिवार्यचिन्तनीया सुरभारती सुरम्या श्रीरामकृष्णलीला।
शिष्य